अभिवादये अहमस्मि लता। आयान्तु प्रथमं प्रवाहिवार्ताः श्रूयन्ताम्। सम्पूर्णे अपि देशे अद्य श्रीराम जन्मोत्सवम् आलक्ष्य महान् उत्साहः। अयोध्यानगरे रामलला इत्येतस्य मस्तके मध्याह्ने 12 वादने विदध्यात् सूर्यतिलकम्। सुरक्षितदर्शनार्थं विहिताः सन्ति तत्र विशेषप्रबन्धाः। अद्य सायं समाप्नुयात् प्रथमचरणात्मकनिर्वाचनाय प्रचाराभियानम्। अन्तिमचरणे राजनीतिकदलैः सर्वात्मना क्रियते प्रचारः। अप्रैल मासस्य 19 दिनाङ्के 12 राज्येषु भविष्यति मतदानम्। निर्वाचनप्रचारमुद्दिश्य प्रधानमन्त्री नरेन्द्र मोदी समाचरति अनुक्रमं प्रचारम्। अद्य असमराज्यस्य नलवाडी स्थलस्य अनन्तरं त्रिपुरा राज्ये कुर्यात् जनसभां। तावत् तृणमूल इति दलस्य नेत्री ममता बैनर्जी इत्येषा अपि असमराज्यस्य सिल्चर स्थले समाचरिष्यति निर्वाचनप्रचारम्। निर्वाचनपरस्य संघटनस्य अन्तर्गतम् उत्तरप्रदेशे प्रथमं तावत् सहैव दर्शनं भविष्यति। राहुल गान्धी अखिलेश यादव इति नेतृद्वयस्य। प्रियंका गान्धी सहारनपुरे, मायावती इत्येषा तावत् उत्तरप्रदेशात् बहिः अलवर स्थले कुर्यात् प्रचारम्। तेजस्वी यादवं समेत्य अन्येऽपि नेतारः यथाशक्ति समाचरन्ति प्रचारम्। छत्तीसगढ़ राज्यस्य कांकेर स्थले संघर्षावधौ 29 नक्सलवादिनः व्यापादिताः, 3 सैनिकाः व्रणिताः, अस्त्रशस्त्राणि प्राप्तानि। ततः बस्तर स्थले आयोक्ष्यमाणात् निर्वाचनात् प्राक् सुरक्षाबलैः प्राप्ताः महती सफलताः। ईरान देशे कृताक्रमणम् आलक्ष्य इस्राएल देशे युद्धगत मन्त्रिमण्डलस्य मन्त्रणा अद्य। ब्रिटेन देशस्य प्रधानमन्त्री ऋषि सुनक इत्येषः इस्राएल देशस्य प्रधानमन्त्रिणा समं कृतवान् संवादम्। इस्राएल देशः तेन सुरक्षायै समाश्वासितः। अपि च जोस बटलर इत्येतस्य शतकबलेन पराजितं कोलकाता नाइट राइडर्स इत्येतत् दलम्। राजस्थान रॉयल्स इति दलेन क्रीडकद्वयस्य सुरक्षापुरस्सरं पराजितम्। अद्य तावत् गुजरात टाइटन्स इत्येतत् दलस्य सामुख्यं दिल्ली कैपिटल्स इति दलेन समं भवेत्। अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। लोकसभा निर्वाचनेभ्यः प्रचारकार्यं तीव्रगत्या प्रवर्तमानमस्ति। प्रधानमन्त्री नरेन्द्र मोदी अपि एतस्मिन् क्रमे भाजपादलस्य विजयार्थम् अहोरात्रं प्रचारकार्यं कुरुते। तावत् प्रधानमन्त्री अद्य असम त्रिपुरा राज्ययोः प्रवासे अस्ति। प्रथमम् असौ असमराज्यस्य वारपेटा लोकसभा क्षेत्रस्य नलवाडी स्थाने प्रातः 11 वादने नैर्वाचनिकीं प्रचारयात्रां सम्बोधयिष्यति। वारपेटातः असम गण परिषदः फणी भूषण चौधरी राष्ट्रीय जनतांत्रिक संयुतेः पक्षतया निर्वाचनरणे प्रत्याशी अस्ति। वारपेटा इत्यस्य अनन्तरं प्रधानमन्त्री नरेन्द्र मोदी त्रिपुरा राज्यस्य अगरतला इत्यत्र गमिष्यति। अगरतलायाः स्वामी विवेकानंद प्रांगणे प्रधानमन्त्री प्रचारयात्रां सम्बोधयिष्यति। प्रधानमन्त्री मंगलवासरे सन्ध्याकाले गुवाहाटीं प्राप्तवान् आसीत्, यत्र मार्गप्रचारयात्राकाले असौ लोकाभिवादनं कृतवान् आसीत्। प्रधानमन्त्री नरेन्द्र मोदी गतदिने बिहार पश्चिम बंगालयोः निर्वाचनप्रचारं कृतवान्। लोकसभा निर्वाचनस्य प्रचारक्रमे सर्वादौ प्रधानमन्त्री बिहारराज्यस्य गयास्थलं प्राप्य जनसभां सम्बोधितवान् आसीत्। सः उक्तवान् आसीत् यत् जून मासस्य 4 दिनाङ्के पुनः एकवारं मोदी प्रशासनं सत्तां सम्भालयिष्यति। अथ राष्ट्रिय जनतांत्रिकदलं भूयोऽपि 400 आसनानि प्राप्स्यति। ये चुनाव विकसित भारत, विकसित बिहार के उसी संकल्प का चुनाव है। गया की धरती पर उमड़ा ये जन सैलाब, ये अपार जन समर्थन, आपका ये उत्साह साफ बता रहा है कि फिर एक बार
फिर एक बार 4 जून 4 जून 4 जून अवधेयं यत् गया संसदीय क्षेत्रतः राष्ट्रीय जनतांत्रिक संयुतेः प्रत्याशिः हिन्दुस्तानी आवाम मोर्चा इत्येतस्य दलस्य अध्यक्षः जीतन राम मांझी इत्येषः निर्वाचनं स्पर्धते। भारतीय जनता पार्टी दलस्य अध्यक्षः जेपी नड्डा गतदिने तमिलनाडुराज्यस्य रामनाथपुरम क्षेत्रे मार्गप्रचारं कृतवान्। लोकसभा निर्वाचनम् आलक्ष्य भाजपेति दलस्य अध्यक्षः जेपी नड्डा तावत् तमिलनाडुराज्यस्य तेनकासी पेरम्बोलूरु इत्येतयोः स्थलयोः अपि मार्गप्रचारं कृतवान् आसीत्। अवधेयं यत् तमिलनाडुराज्यस्य सर्वेषु अपि 39 आसनेषु प्रथमचरणात्मकं मतदानम् एप्रिल मासस्य 19 दिनाङ्के अनुष्ठास्यते। कांग्रेस दलस्य नेता राहुल गांधी गतदिने केरलराज्यस्य कोझिकोड स्थले मार्गीयं प्रचारं कृतवान्। अत्रान्तरे महान् जनसागरः दृष्टिङ्गतः। जनान् सम्बोधयन् कांग्रेस नेता राहुल गांधी उक्तवान् यत् कांग्रेस इंडी संयुतिदलं संविधान संरक्षणार्थम् अस्ति सर्वात्मना प्रयतमानम्। भाजपा नेता केंद्रीय मंत्री च अनुराग सिंह ठाकुरः उधमपुर कठुआ डोडा लोकसभासने भाजपा प्रत्याशिनः डॉक्टर जितेन्द्र सिंहस्य समर्थने किश्तवाड़ इत्यत्र सार्वजनिकीं प्रचारयात्रां संबोधितवान्। असौ तत्र भाजपा समर्थनाय लोकेभ्यः धन्यवादवचांसि प्रकटितवान्। तत्रैव अनुराग ठाकुरः विपक्षम् आक्षिपन् उक्तवान् यत् ये 6 वर्षाणि देशे विकासं न कृतवन्तः ते भाजपा संकल्पपत्रे किमपि द्रष्टुं न शक्नुवन्ति। आम आदमी पार्टी दलेन लोकसभा निर्वाचनाय 4 प्रत्याशिनां सूचिः प्रकाशिता। एतस्यां सूच्यां पंजाब राज्यस्य 4 आसनेभ्यः प्रत्याशिनां नामोद्घोषणम् अस्ति। आम आदमी पार्टी दलेन प्रकाशितायाः सूच्याः अनुसारं तावत् फिरोजपुर लोकसभा सनतः जगदीप सिंह काका बराड़ इत्यसौ गुरदासपुरतः अमन शेर सिंहः, जालंधरतः पवन कुमारः टीनू इत्येषः अथ लुधियानातः अशोक पराशर पप्पी इत्येषः च प्रत्याशिनः भविष्यन्ति इति। छत्तीसगढ़ राज्यस्य कांकेर स्थले संघर्षावधौ 29 नक्सलवादिनः व्यापादिताः जाताः। अत्रान्तरे संघर्षावधौ 3 सैनिकाः अपि व्रणिताः जाताः। ततः अस्त्रशस्त्राणि अपि प्राप्तानि। बस्तर स्थले आयोक्ष्यमाणात् निर्वाचनात् प्राक् सुरक्षाबलैः महती सफलता प्राप्ता इत्यपि अस्ति अवधेयम्। रामलला इत्येतस्य प्राणप्रतिष्ठा समारोहस्य अनन्तरं श्रीधाम्ने अयोध्यानगरे श्रीराममन्दिरे भगवतः रामलला इति बालस्वरूपस्य प्रथमः जन्मोत्सवः अत्यन्तम् आकर्षकः भव्यः च स्यात्। एतदर्थं श्रीराम जन्मभूमि तीर्थक्षेत्रन्यासद्वारा सर्वव्यवस्थाः उपकल्पिताः सन्ति। अद्य श्रीरामनवमी पर्वणि प्रभूतमात्रायां श्रद्धालवः तत्र सरयू नद्यां स्नानं कृत्वा भगवतः दर्शनार्थं प्राप्नुवन्तः सन्ति। समग्रे अपि देशे अद्य श्रीराम जन्मोत्सवम् आलक्ष्य महान् उत्साहः अस्ति। अपराह्ने 12 वादने तावत् भगवतः ललाटं सूर्यतिलकसमन्वितं भवेत्। एतस्मिन् अवसरे सर्वविधि व्यवस्थाः श्रीराम जन्मभूमि तीर्थक्षेत्रन्यासेन कृताः सन्ति। अथ प्रशासनपक्षतया अयोध्या क्षेत्रस्य आरक्षिनिरीक्षकः प्रवीणकुमारः संसूचितवान् यत् रात्रौ 2 वादनतः सरयू घट्टे भक्ताः स्नानं कुर्वन्ति। प्रातः 3:30 वादनतः एव भगवतः दर्शनं प्रवर्तमानमस्ति। एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्। सिर्फ डीडी न्यूज पर